भगवते रुद्राय नमस्ते रुद्रमन्यवपुरोषरिषभे नमः नमस्ते अस्तुधनतये बाहुभ्यामुपते नमः यातईश शिवतमा शिवं बभूव केतनुः शिवाशरव्यायात भतया नो रुद्रमृळया याते रुद्र शिवा तनोरघोरा पापकाशिनी तया नः सदुभाषन्तमया गिरिशन्ताभिलाषीः गिरिशन्तास्ते विपर्ष्यस्तवे शिवान् गिरित्रयान् गुरुमायुषे पुरुषं जगत् शिवे नमः अध्यवोचतधिवक्ता प्रथमो दैव्योऽभिषक अहिमुष्ट सर्वान् जम्भयन् सर्वाश्रयातु धान्या असौ यक्षाम्रो अरुणरुतमभ्युषुमनकला ये चेमागुं रुद्रा अमिता भिक्षुश्रिता असौ योपसर्पविरीरग्रीवो विलोहितः उदयनं गोपालशन्वरहार्यः उदयनं विश्वाभूतानि सविष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे नमस्ते अस्त्वायुधाय उवाभ्यामुदते नमो बाहुभ्यामुदते हन्मनो हेत्यस्मान् वेनक्तु विश्वः अतो यैषु विश्ववादे अस्मन्निकेतम् श्रीविष्णवे नमः नमस्ते अस्मद्भगवन्निषे स्वाय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिराज्ञाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमाय शिवाय महादेवाय नमः। ॐ नमो
कीनापतये नमो नमः कृष्णाय मापतये सत्त्वानां पतये नमः नमो
पर्विणे च भूमिने च नमो बिल्विने च वचिने च नमः सुगाय च सुखेनाय च नमो तुंगाय च नमो कृष्णवे च ब्रह्मचाय च नमो दूताय च प्रहिताय च नमो निजंगिने च श्रुतिमते च नमस्ते श्रेष्ठये च युधिने च नमः स्वारुपाय च गन्धवे च नमः श्रुत्याय च भक्त्याय च नमः कामक्याय च नित्याय च नमः सूर्याय च सरस्याय च नमो नाथ्याय च यशस्याय च नमः पूज्याय च भक्त्याय च नमो वर्ष्याय च वर्ष्याय च नमो देव्याय च विद्याय च नमो ईद्याय च भव्याय च नमो वाद्याय च रेष्याय च नमो वास्तव्याय च वासुदेवाय च नमः सोमाय च रुद्राय च नमः साम्राय च वरुणाय च नमः शृंगाय च पशुपतये च नमो रुद्राय च भीमाय च नमो अग्रेवताय च भूदेवताय च नमो हन्त्रे च हीयसे च नमो हरिकेशेभ्यो नमः सहस्राय शम्भवे च दुहवे च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थाय च पूज्याय च नमः पदाय च नमः पदनाय चोदरनाय च नमः आहाराय च नमः शिष्याय च हेत्याय च नमः शिगत्याय च महत्याय च नमः इन्द्रियाय प्रमथ्याय च नमः केवंशयाय क्षयणाय च नमः कपर्दिने च रसये च नमो गोवर्ष्याय च गुह्याय च नमः सत्याय च यज्ञाय च नमः काट्याय च वैश्याय च नमो विदयाय च वेद्याय च नमः पावो सत्याय च रजस्याय च नमः शुच्याय च हर्याय च नमो लोप्याय चोलोप्याय च नमः पूर्ण्याय च सुन्याय च नमः पद्म्याय च नासिकाय च नमः पूर्ण्याय च पाविधिरते च नमो आकिरते च भगिरते च नमो देवाय
यथा तोकाय रुद्रियं यथा नो मित्रो वरुणो यथा रुद्रष्टिके तदे यथा विश्वे सदोषसः दासपतिं मेधपतिं रुद्रञ्जला